श्री गणेश पंचरत्नम् मुदाकरातमोदकं सदा विमुक्ति साधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशि देवदैत्यकं नदाशुभाशुनाशकं नमामि तं विनायकं नदेतरादिभीकरं नवोदितार्कभास्वरं नमच्छुरारिनिर्जरं नदादिकापदुत्तरं सुरेश्वरं निधीश्वरं गणेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेधरोदरं हरं हरेव भद्रभक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्जनादिमाजनं चिरञ्जनोतिपाजनं पुरारिपूर्वनन्दनं सुरारिगर्भचर्वणं प्रभञ्जना च बीजनं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणं नितान्तकान्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय निरन्तरे निरन्तरं वसन्तमेव योगिनः तमेव तं विचिन्तयामि सन्ततं महागणेश पञ्चरत्नमादरेण योऽन्वहं प्रगल्भति प्रपातके